राजधानी राज्य क्षेत्र शासन संशोधन विधेयकं संसदा अनुमतम्। एतत् समर्थने 31 मतानि विरोधे च 2 मतानि प्राप्तानि। तत्रैव उच्चसदने जन्ममृत्युपञ्जीकरण संशोधन विधेयकमपि अभ्युपगतम्। दिल्ली सेवा विधेयके मतदानावधौ संकटापन्नम् आपदलम्। 5 सांसदाः सारोपं कथितवन्तः यत् आपदलस्य सांसदः राघव चड्ढाः अनुमतिं विना एव तेषां हस्ताक्षराणि कृतवान्। भाजपादलेन कृतं समाह्वानं राज्यसभायाः उपसभापतिः निरीक्षणाय आश्वासनं कृतवान्। विपक्षेण आनीते अविश्वास प्रस्तावे लोकसभायां भवेत् चर्चा। भाजपादलेन स्वीय सांसदेभ्यः प्रकाशितं सचेतकम्। संसदे संख्याबलं दृष्ट्वा प्रशासनम् अस्ति सर्वथा आश्वस्तम्। राज्यसभायाम् अद्य प्रमुख विधायि कार्याणि सूचीबद्धानि सन्ति। सदने अद्य ऐषमः अंतरसेना संघटन विधेयकं, भारतीय प्रबंध संस्थान संशोधन विधेयकं समेत्य अनेकेषु प्रमुख विधेयकेषु भविष्यति चर्चा। राष्ट्रपतेः दक्षिण भारत यात्रायाः अद्य तावत् अन्तिमं दिनं। राष्ट्रपतिः अद्य पुदुचेरी इत्यत्र एस्पायरिंग फॉर सुपर माइंड इन द सिटी ऑफ कॉन्शियसनेस विषये सम्मेलनम् उद्घाटयिष्यति। एशियन चैंपियंस ट्रॉफी इत्येतस्यां हॉकी प्रतियोगितायां भारतेन दक्षिण कोरिया दलं 3-2 इत्यङ्कैः पराजित्य उपान्त्यचक्रे अर्जितं स्थानम्। अंकतालिकायां शीर्षस्थाने स्थितस्य भारतस्य बुधवासरे भवेत् पाकिस्तान दलेन सह क्रीडाद्वन्द्वः। भारत वेस्ट इंडीज दलयोः मिथः 5 T20 क्रीडा श्रृंखलायां तृतीया क्रीडा अद्य गयाना इत्यत्र क्रीडिष्यते। भारतीय समयानुसारं तावत् रात्रौ 8 वादने भविष्यति क्रीडारम्भः। श्रृंखलायां भारतं 0-2 इत्यनेन पृष्ठतः अस्ति। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। संसदा ऐषमः दिल्ली राष्ट्रीय राजधानी राज्य क्षेत्र शासन विधेयकाय स्वकीया स्वीकृतिः दत्ता। सोमवासरे उच्चसदने राज्यसभायाम् एतद् विधेयकं पारितं गतम्। एतत् समर्थने 31 मतानि विरोधे च 2 मतानि प्राप्तानि। एतत् संशोधन विधेयकाय लोकसभातः प्रागेव स्वीकृतिः लब्धा अस्ति। राष्ट्रपति हस्ताक्षरान्ते एतद् विधेयकं शासनसूत्ररूपं भविष्यति। अथापि दिल्ल्यां स्थानान्तरणपदसम्बद्धस्य केन्द्रप्रशासनस्य अध्यादेशस्य स्थानं ग्रहीष्यति। विधेयके सञ्जातं विवादम् उत्तरन् केन्द्रीय गृहमन्त्री अमित शाहः केजरीवाल प्रशासनं कांग्रेस दलं च बहुतरम् आलोचयत्। सः उक्तवान् यत् दिल्ली सम्बद्धानां विधीनां संरचनायाः संसदः अधिकारः अस्ति। 239 AA3C के अनुसार संसद को, ये भी ध्यान से सुने सदन, संसद को राष्ट्रीय राजधानी क्षेत्र दिल्ली की विधानसभा द्वारा बनाए गए किसी भी कानून को संशोधित करने का, उसका स्वरूप बदलने का या उसको निरस्त करने का भी अधिकार दिया गया। और मानने वाले हम लेकर नहीं आए, कौन लाए? आज जो राजनीतिक जरूरियात के कारण आप पार्टी की गोदी में बैठी है, वो कांग्रेस पार्टी ये संविधान संशोधन लेकर आई। ये हम समितेः प्रस्तुत प्रस्तावे तेषां नामानि विना अनुमतिं प्रदत्तवान्। येषां नामानि तत्र सन्ति ते एतं प्रकरणं विशेषाधिकारप्रकरणं घोषयन्तः निरीक्षणाय याचनां कुर्वन्ति। राज्यसभायाः उपसभापतिः हरिवंशः निरीक्षणाय आश्वासनं तत्र कृतवान्। Sir,
Just one second. Just one second. 72(2). It says, no member shall be appointed to a select committee if he is not willing to serve on the committee. The mover, and I repeat again, the mover shall ascertain whether a member proposed to be named by him is willing to serve on the committee. Sir, no such discussion has been done by me. Thank you. My name has been taken without my permission, Dr. sir. Susmit Patra This ji, is a matter of please, privilege. How please, did I name the member? Please take your case. I do not understand. Please take your... केन्द्रीय गृहमंत्री अमित शाह आपदलस्य सांसदेन प्रस्तुत प्रस्तावे भ्रष्टाचार प्रयासं कठोरतया आपत्तिं कृतवान्। सः एतस्य प्रकरणस्य निरीक्षणाय याचनाय एतत् प्रकरणं गभीरम् उक्तवान्। जन्म मृत्यु पंजीकरण संशोधन विधेयकं ह्यः राज्यसभया पारितम् अभवत्। तदनुसारं जन्म मृत्यु पंजीकरण संशोधनान्ते जनानां पार्श्वं यत् प्रमाणपत्रं भविष्यति तत् प्रत्येक सुविधा ग्रहणे सहायकृत् भविष्यति। अथाप्यत्र तत्र उक्तमस्ति यत् अन्यसेवाः अपि तत्र सम्मिलिताः भविष्यन्ति। के माध्यम से जन सुविधाएं बढ़ेगी, जनमानस की सुविधा, तकनीकी प्रगति, सरकार की जरूरतें जो जनहित में होती है उसको ख्याल में रखते हुए यह संशोधन विधेयक लाई गई है। यह जन्म मृत्यु पंजीकरण प्रक्रिया सरल और जवाबदेह होगी, योजनाओं को सुचारू रूप से चलाने में मदद करेगी, न्यूनतम मानवीय हस्तक्षेप और प्रभावी प्रशासन के साथ साथ सरकार को विभिन्न योजनाओं को सुचारू रूप से चलाने में मदद मिलेगी। महोदय, यह डिजिटल होगा। मोदी प्रशासनं विरुध्य विपक्षनीते अविश्वास प्रस्तावे अद्य लोकसभायां चर्चा भविष्यति। तदर्थं त्रिदिवसात्मिकी प्रायः मध्याह्ने 12 वादने चर्चा आरभेत्। संसदे संख्याबलकारणात् प्रशासनम् अयं प्रस्तावः अधः पतेत् इति आश्वस्तमस्ति। अपरतः अनेकानि दलानि सन्ति यानि एनडीए दलपक्षे न सन्ति, तथापि तानि एतत् अविश्वासप्रस्तावं विरुध्य सन्ति। संसदः प्राइवेट सत्रे अद्य अनेक विधायि कार्याणि सूचीबद्धानि सन्ति। राज्यसभायाम् अद्य अनेक विधायकानि सूचीबद्धानि सन्ति, यत्र अंतरसेना संघटन विधेयकं चर्चायै पारितं च करणाय प्रस्तावः प्रस्तोष्यते। यत्रैव भारतीय प्रबंध संस्थान विधेयकमपि चर्चायै प्रस्तोष्यते। अनेन सहैव राष्ट्रीय दंत चिकित्सायोग विधेयकं पारितं करणाय सदनपटले स्थापयिष्यते। निरसन संशोधन विधेयकमपि चर्चायै पारितं करणाय च प्रस्तावः प्रस्तोष्यते। तत्रैव संविधानादेश संशोधन विधेयकमपि पारितं करणाय सदनपटले प्रस्तोष्यते। भाजपादलेन अद्य संसदीय दल समुपवेशनम् आहूतमस्ति। उपवेशने प्रधानमंत्री मोदी, गृहमंत्री अमित शाह, जेपी नड्डा अथ अन्ये सर्वे सांसदाः मन्त्रिणः च उपस्थिताः स्युः इति संभावना अस्ति। बुधैः लोकसभायाम् अविश्वासप्रस्ताव विषयक चर्चातः प्राग् एतद् उपवेशनं विशिष्टम् आमान्यते। उपवेशने दलप्रमुखेण सांसदेभ्यः विशिष्टनिर्देशाः अपि दातुं शक्यन्ते। राष्ट्रपतिपदासीना द्रौपदी मुर्मु तमिलनाडु राज्यस्य पुडुचेरी केन्द्रशासित प्रदेशस्य च यात्रायामस्ति। तस्याः दक्षिण भारत यात्रायाः तावत् अद्य अन्तिमं दिनम् अस्ति। राष्ट्रपतिः अद्य ऑरोविले प्रदर्शिनीम् अथ च मातृमन्दिरं द्रष्टुं गमिष्यति। सहैव एस्पायरिंग फॉर सुपर माइंड इन द सिटी ऑफ कॉन्शियसनेस इत्येतस्मिन् विषये सम्मेलनम् अपि उद्घाटयिष्यति। ततः च राष्ट्रपतिः औरबिन्दो आश्रमम् अपि गच्छेत्। अवधान विषयः अस्ति यत् राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मु वर्यायाः दक्षिण भारत प्रवासः अगस्त मासस्य 5 दिनाङ्के आरब्धः आसीत्। इतः पूर्वं राष्ट्रपतिवर्या चेन्नईनगरे मद्रास विश्वविद्यालयस्य 65अधिकैकशततमं दीक्षान्तसमारोहं सम्बोधितवती। अथ च चेन्नई राजभवने तमिलनाडु राज्यस्य पीवीटीजी इत्यस्य सदस्यान् अपि मिलितवती। सहैव राष्ट्रपतिवर्या विलियानूर इत्यत्र 50 रोगिशय्या सुविधायुतस्य चिकित्सालयस्य दृश्यश्रव्यमाध्यमेन उद्घाटनम् अपि कृतवती। ज्ञानवापी परिसरे पुरातत्वविभागस्य समीक्षणम् अद्य 5मे दिवसे अपि प्रवर्तमानः अस्ति। अतः प्राक्
ह्यः विशेषज्ञदलेन आदिनं परिसरे वैज्ञानिकम् अध्ययनं कृतम्। ज्ञानवापी परिसरस्य सन्नद्धचित्राधारेण लभमाना आकृतिः, तन्निर्मितिः, निर्माणस्य च विवृतिः अंकिता। भित्तिकायाः सम्यक् आधुनिकतकनीकमाध्यमेन 3D चलचित्रं दृश्यश्रव्यं च कृतम्। वाराणस्या न्यायालयादेशेन समीक्षणस्य पूर्वं विवरणं न्यायालयाय विशेषज्ञदलेन समर्पयिष्यते। एशियन चैंपियंस ट्रॉफी इत्येतस्यां हॉकी प्रतियोगितायां भारतेन दक्षिण कोरिया दलं 3-2 इत्यङ्कैः पराजित्य उपान्त्यचक्रे स्थानम् अर्जितम्। अंकतालिकायां शीर्षस्थाने स्थितस्य भारतस्य बुधवासरे पाकिस्तान दलेन सह क्रीडाद्वन्द्वः भविष्यति। भारत वेस्ट इंडीज दलयोः मिथः पंच T20 क्रीडा श्रृंखलायां तृतीया क्रीडा अद्य गयाना इत्यत्र क्रीडिष्यते। भारतीय समयानुसारं तावत् रात्रौ 8 वादने क्रीडारम्भः भविष्यति। भारतं श्रृंखलायां 0-2 इत्यनेन पृष्ठतः अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। परं गमनात् प्राक् राष्ट्रियहस्तवेमदिवसोपलक्ष्ये विदेशेषु एतत् समृद्धनिधिसारकवृत्तं पश्यन्तः भवन्तु। तत्र भवन्तः तावत् मङ्गलं कामयामहे।